శ్రీమద్ రామాయణం బాలకాండ తృతీయ సర్గలో రామాయణంలో ఉన్న విషయాలన్నీ కూడా వాల్మీకి మహర్షి సంక్షిప్తవర్ణన అంతా కూడా ఈ సర్గలో చెప్పటం జరిగింది శ్రుతు వస్తు సమగ్రం తద్ధర్మాత్మా ధర్మ సంహితం వ్యక్తమన్వేషతే భూయో యద్వృత్తం ధీమత उपस्पृश्योदकं मुनिः स्थित्वा कृताञ्जलिः प्राचीनाग्रेषु दर्भेषु धर्मेणान्वेषते गतिम् रामलक्ष्मणसीताभिराज्ञा दशरथेन च सभार्येण सराष्ट्रेण यत्प्राप्तं तत्र तत्त्वतः सहितं भाषितं चैव गतिर्यायच्च चेष्टितम् तत्सर्वं धर्मवीर्येण यथावत् सम्प्रपश्यति स्त्रीतृतीयेन च तदा यत्प्राप्तं चरतावने रतावने सत्यसन्धेन रामेण तत्सर्वं चान्ववेक्षितम् ततः पश्यति धर्मात्मा तत्सर्वं योगमास्थितः पुरा यत्तत्र निवृत्तम् पाणावामलकम् यथा तत्सर्वं तत्त्वतो दृष्ट्वा धर्मेण स अभिरामस्य रामस्य रामस्याचरितं रामस्या कर्तुमुद्यतः कामार्धगुणसंयुक्तं धर्मार्धगुणविस्तरम् समुद्रमिव रत्नाढ्यं सर्वश्रुतिमनोहरम् तत्सर्वं तत्त्वतो दृष्ट्वा धर्मेण समःच्युतिः अभिरामस्य चरितं कर्तुमुद्यतः कामार्धगुणसंयुक्तं धर्मार्धगुणविस्तरम् समुद्रमिव रत्नाढ्यं सर्वश्रुतिमनोहरम् स यथा कथितं पूर्वं नारदेन महर्षिणा रघुवंशस्य चरितं भगवान् ऋषिः जन्मरामस्य